मूकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। प्रियाः श्रोतारः, भगवते श्रीरामचन्द्राय प्रणति पुरस्सरम् एतस्मिन् संस्कृत साप्ताहिकी कार्यक्रमे भवतां समेषां हार्दं स्वागतं व्याहरामि। इयमहं कार्यक्रमस्योद्घोषिका रचा झा। भवद्भ्यः सर्वेभ्यः दीपोत्सवस्य हार्दिकीः शुभकामनाः। श्रोतारः, जानीमो वयं यत् अस्माकं भारतराष्ट्रं पर्वणां राष्ट्रमस्ति। दीपोत्सवेन सहैव एतस्मिन् कार्तिकमासे धनत्रयोदशी, गोवर्धनपूजा, भ्रातृद्वितीया, छठ इति सूर्यषष्ठी इत्युत्सवाः अपि आचर्यन्ते। आशासे यत् एतानि पर्वाणि भवतां जीवने सुखं, शान्तिं, समृद्धिं च आनेष्यन्ति। श्रोतृवृन्दाः, दीपोत्सवस्य पर्वणि यथा वयम् अस्माकं जीवने प्रकाशम् अनुभवामः, तथैव सुभाषितमपि अस्मासु ज्ञानस्य प्रकाशं जनयति। तर्हि आगच्छन्तु अविलम्बं कार्यक्रमस्य शुभारम्भं कुर्मः सुमधुर सुभाषितेन, यच्च प्रस्तौति मम सहयोगी गणेश हेगडे। उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः, न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। अर्थात मेहनत से ही कार्य सिद्ध होते हैं, केवल मन की इच्छाओं से नहीं। यथा सोए हुए सिंह के मुंह में हिरण प्रवेश नहीं करते हैं। अहो समीचीनम्, धन्यवादाः भवते। भोः श्रोतृवृन्दाः, अधुना क्रमो वर्तते प्रसङ्गप्रभागस्य, यत्र भगवतः श्रीरामस्य स्तुतिं प्रस्तौति मम सहयोगिनी निधिः झा। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदाम। अति सुन्दरम्। श्रोतारः, एतस्मिन् क्रमे एव अधुना साप्ताहिकी वार्ता प्रभागे शृण्वन्तु गत साप्ताहिकीः प्रमुखाः चिताः काश्चन देश विदेशेषु घटिताः वार्ताः साधना शर्मणा। प्रधानमन्त्री नरेन्द्र मोदी आन्ध्रप्रदेशे बहूनां विकासपरियोजनानां प्रारम्भं करोति। गृहमन्त्री अमित शाहः न्याय प्रत्यर्पण सम्मेलनम् उद्घाटितवान्। 30-उत्तर-2000तम कॉमनवेल्थ गेम इति क्रीडानाम् आयोजनस्य अनुमोदनं भारतेन प्राप्तम्। दिल्ली एनसीआर मध्ये सर्वोच्च न्यायालयेन हरित विस्फोट क्रीडनकानां विक्रयः अनुमतः। श्रीलंका, ब्राजील, किर्गिस्तान देशानां प्रतिनिधयः भारतम् आगतवन्तः। रक्षामन्त्री राजनाथ सिंहेन ब्राजील उपराष्ट्रपतिना सह संवादः कृतः। संयुक्तराष्ट्रेण अफगान पाक सीम संघर्षे चिन्ता व्यक्ता। बिहार प्रदेशे निर्वाचन प्रक्रिया तीव्रा। एनडीए दलेन प्रत्याशीनां सूची प्रकाशिता। महाराष्ट्रे जैविक प्रमाणपत्र संस्थाः परीक्ष्यन्ते। राजस्थाने बस दुर्घटनायां 20 जनाः मृताः। छत्तीसगढ़े 27 माओवादिनः आत्मसमर्पणं कृतवन्तः। जॉबी मैथ्यू विश्व चैम्पियनशिप स्पर्धायां कांस्यपदकम् अर्जितवान्। क्रिकेट निकष स्पर्धायां भारत वेस्टइण्डीज दलयोः भारतस्य विजयः। सितम्बर मासे भारतस्य पण्य विपणन मूल्याधारिता मुद्रास्फीतिः 0.13%। आन्ध्रप्रदेश, केरल, तमिलनाडु प्रदेशेषु अतिवृष्टेः संभावना, अपि च दिल्ली समीपस्थ क्षेत्रेषु लघुवृष्टिः तथा शीतस्य वृद्धिश्च संभाव्यते। अयि श्रोतृजनाः, यथा श्रुतमस्माभिः यत् तमसो मा ज्योतिर्गमयः, अतः प्रभागोऽयमपि एवमेव वर्तते। तर्हि आयान्तु शृण्मः अद्यतनीयः विशिष्टसंवादः अस्माकं सहयोगिना युवराजेन सह।
नमो नमः प्रिय श्रोतारः भवद्भिः श्रूयते संस्कृत साप्ताहिक्याः विशेष परिचर्चा। अत्र अस्माभिः साकं प्रशासनेतर विद्यालयानां छात्रेषु संस्कृतं प्रति अभिरुचिः तल्लाभश्च इति विषये परिचर्चार्थम् उपस्थितः अस्ति दिल्लीस्थ प्रशासनेतर नोट्रेडेम विद्यालयस्य सुप्रसिद्धः संस्कृत शिक्षकः लेखकः संस्कृत प्रसारकश्च डॉक्टर विजय प्रकाश रतुडीवर्यः। मान्यवर हार्दिकम् अभिनन्दनम् अस्ति अत्र भवतः। नितरां प्रसन्नोऽस्मि, भवतेऽपि धन्यवादाः। अस्तु विजयवर्य, सर्वादौ वयम् एतत् ज्ञातुमिच्छामो यत् अद्यतने आधुनिके युगे यत्र छात्राः नवनवाः वैदेशिक भाषाः प्रति आकर्षिताः जायन्ते तदा एतादृशे समये भवान् स्वकीये विद्यालये विद्यार्थिनां संस्कृतं प्रति कीदृशीम् अभिरुचिं पश्यति? शोभनः प्रश्नः पृष्टो भवता। पूर्वं संस्कृत कठिन भाषा इति मन्यते स्म, किन्तु अधुना बालका तत्र संस्कृतं प्रति नूतनं रुचि दर्शयन्ति। यदा कोमलमतीनां छात्राणां हृदयेषु एषा भावना प्रतिपाद्यते संस्कृतं विज्ञानस्य, गणितस्य, कंप्यूटर विज्ञानस्य च मूलभाषा अस्ति, तदा ते उत्साहेन संस्कृतं पठन्ति। मम विद्यालये संस्कृत काव्य पाठ प्रतियोगिता, संवाद अभ्यास, गीता श्लोक वृत्ति च अथ च रुचिकरा संस्कृत गतिविधयः अपि समये समये छात्राणां मार्गदर्शनार्थम् आचार्यते। एतेन माध्यमेन तेषाम् आकर्षणं निरन्तरं वर्धते। अतः कथयितुं शक्यते नोट्रेडेम विद्यालये संस्कृतमयं वातावरणं वर्तते। बहु शोभनं महोदय। साम्प्रतिके समये यदा सर्वे छात्राः गतानुगतिकरीत्या आधुनिक विषयान् पठितुं धावन्ति तदा छात्रेषु संस्कृत पठनस्य रुचिः कथं वर्धयितुं शक्यते? किम् पारस्परिक पद्धतिभिः साकं कतिपय नवीन प्रयोगाश्चापि अत्र सन्ति आवश्यकाः? अयमपि सान्दर्भिकः प्रश्नः। वस्तुतः पारम्परिका शिक्षण पद्धतयः अत्यावश्यकाः, किन्तु अद्यतनयुगे नवीनाः प्रयोगाः अनिवार्याः। संस्कृत नाट्यमञ्चनं, संस्कृत दिवस पालनं, कथा प्रकथनं, संवाद शिक्षणम् इत्यादिभिः नूतन प्रयोगे इति अनुभवन्ति। एवं ते स्वयमेव तत्र आसक्ता भवन्ति इत्यस्ति मम विशिष्टानुभवः। शोभनं महोदय। अतः बहुरोचकं परामृष्टं भवता। अस्यामेव दिशि अतोऽपि चलामः। संस्कृतं केवलं भाषा नास्ति, प्रत्युत भारतीय संस्कृतेः जीवनदर्शनस्य आत्मतत्त्वमस्ति। एतां भावनां छात्रेषु प्रापयितुं शिक्षकस्य का वा भूमिका भवेत् इति विषये किमस्ति भवतः अभिमतम्? सत्यम् आह भवान् युवराज महोदय। पाठनकाले शिक्षकः अत्र मुख्य प्रेरकः भवति। यदि शिक्षक संस्कृत केवलं विषयरूपेण न पाठयेत्, अपितु जीवनमूले योजयेत्, यथा सत्यं, करुणा, शीलम्, अनुशासनम्, तर्हि छात्रेषु संस्कृत प्रेमः स्वतः प्रस्फुटति। शिक्षकस्य आचरणमेव तेषां प्रति प्रेरणास्रोतः भवति। अथ चास्माकं जन्मादारभ्य मृत्युपर्यन्तं यानि संस्कारानुष्ठानानि अनुष्ठीयन्ते तान्येव संस्कृतसम्बद्धानि इति प्रतिपाद्य अतोऽपि छात्रान् जीवनदर्शनविषये बोधयन् आवश्यकम्। निश्चप्रचम्। संस्कृते मूल्यशिक्षायाः अद्भुता शक्तिः वर्तते। यदि वयं संस्कृतस्य लाभविषये वदामश्चेत् भवतः अनुभवे संस्कृतस्य अध्ययनेन विद्यार्थिनां मानसिक विकासे, भाषा शुद्धता सन्दर्भे, नैतिकमूल्येषु च कीदृशः सकारात्मकः प्रभावः भवति? कृपया प्रोच्यताम्। उत्तमः प्रश्नः उत्थापितः भवता। संस्कृताध्ययनात् विद्यार्थीनां स्मरणशक्तिः वृद्धि, एकाग्रता वर्धनं च भवति इति तु वैज्ञानिकैरपि उच्यते। संस्कृतस्य वाक्यरचना तर्कसङ्गता अस्ति, येन बुद्धेः विकासः भवति। श्लोकपाठेन तेषां मनोबलं, संस्कारः, चित्तशुद्धिः च वर्धते। एषा भाषा मनः मस्तिष्कयोः सन्तुलनं स्थापयति। अतः
बालानां सर्वांगीण विकासे संस्कृतं सर्वतोदृशा वर्तते लाभदायकम्। सत्यम्, अतिशय प्रेरकं प्रतिपादितम्। सम्प्रति चलामः आधुनिकयुगं प्रति। किं स्मार्ट् कक्षाः, मोबाइल एप्स् इति उपागमाः, सोशल मीडिया इति सामाजिक सञ्जालीयाः माध्यमाः साधनत्वेन संस्कृतं प्रति बालकानाम् अभिरुचिवर्धनार्थं भवन्ति सहायकाः। युगानुकूलोऽयं प्रश्नः, सन्देहः नास्ति। आधुनिक साधनानि यदि यथोचितं प्रयुज्यन्ते तर्हि संस्कृत अध्यापनम् अत्यन्तं रोचकं भवति। यथा संस्कृत शब्दलेखा, क्विज इति प्रश्नमञ्च उपागमाः, ऑनलाइन वार्तालाप, यूट्यूब संस्कृत चैनल इत्यादयः छात्राणां ज्ञानवर्धनार्थम् उपयुक्ताः भवन्ति। एतेन संस्कृतं पुरातनम् इति न अपितु समसामयिकम् इति अनुभवन्ति छात्राः। अथ च साधनानाम् उपयोगेन छात्राणां मतो संस्कृतं चिरस्थायिरूपेण तिष्ठति इति मे मतम्। सत्यमुक्तं भवता। अधुनाहम् अन्तिमं प्रश्नं प्रष्टुमिच्छामि। यतो हि अस्माकं कार्यक्रमम् अभिभावकाः अपि शृण्वन्ति, अतः अभिभावकरूपेण वयं निजबालकान् संस्कृतं पठितुं कथं प्रेरयितुं शक्नुमः, कृपया प्रोच्यताम्। अयमपि उत्तमः प्रश्नः। वस्तुतः अभिभावका एव प्रथमे शिक्षकाः भवन्ति। यदि ते गृहे एव संस्कृतश्लोकान् पाठयन्ति, संस्कृतगीतानि श्रावयन्ति, शृण्वन्ति, शुभप्रभातं, धन्यवादः, क्षन्तव्यं चेति शब्दान् प्रयुञ्जते, तर्हि बालका स्वाभाविकेन संस्कृतभाषायां संस्कारयुक्ताः भवन्ति। संस्कृतं गृहजीवनस्य अङ्गं करणीयम्। एषः सर्वोत्तमः उपायः अभिभावकानां कृते, येन छात्रा मातृदेवो भव, पितृदेवो भव, अतिथिदेवो भव सदृशानां नैतिकमूल्यानामपि सुतरां पालनं कुर्युः इत्येव मम कथनम्। अतिशय सुन्दराः प्रेरकाश्च विचाराः भवता अत्र प्रस्तुताः। संस्कृतं वस्तुतः अस्माकं विचाराणां, संस्कृतेः चरित्रस्य च परिष्कारकमस्ति। आकाशवाणी पक्षतः भवते हार्दिकः धन्यवादः। भवते युवकवये, युवराजाय, आकाशवाणी दलाय च ममापि सन्तु धन्यवादाः। नमो नमः। जयतु संस्कृतं, जयतु भारतम्। धन्यवाद। प्रिय प्रेक्षकाः, चलामस्तावत् अग्रिमे संस्कृत दिग्दर्शन प्रभागे यत् सुषमा कुमारी श्रावयति विश्वे संस्कृतस्य विकासाय प्रचाराय च अनुष्ठितान् कार्यक्रमान् वार्तारूपेण। स्नातकोत्तर दर्शन विभागः प्रभात दास फाउण्डेशन इत्यनयोः संयुक्त तत्त्वावधाने आयोज्यमाना एकदिवसीया राष्ट्रिया संगोष्ठी। विषयः अत्र भारतीय दर्शनेषु मोक्षस्य अवधारणा इति अवर्तत। संगोष्ठी एषा स्नातकोत्तर दर्शन विभागीय सभागारे जाता। अत्र अध्यक्षः कुलपतिः कामेश्वर सिंह दरभंगा विश्वविद्यालयस्य प्रोफेसर लक्ष्मी निवास पाण्डेयः अपि अत्र उपस्थितः आसीत्। कामेश्वर सिंह दरभंगा विश्वविद्यालयस्य पूर्व कुलपतिः मुख्य अतिथिरूपेण अत्र उपस्थितः आसीत्। दिल्ली विश्वविद्यालये अखिल भारतीय आन्तरिक गुणवत्ता आश्वासन प्रकोष्ठस्य तत्त्वावधाने संस्कृत विभागस्य सहयोगेन संस्कृत विभागद्वारा समायोजिता ऑनलाइन 5 दिवसीया समग्र संस्कृत व्याकरण राष्ट्रिय कार्यशाला केन्द्रीय संस्कृत विश्वविद्यालये भोपाल परिसरे भोपाल बागसेवनिया संस्कृत मार्गे संस्कृतस्य अधिनियमद्वारा स्थापिते वेब फलके एकस्मिन् स्थापिते लिंक इत्यत्र स्वकीय प्रमाणानां संयोज्य आवेदनानि चलचित्र एवं अभिनेतायाः अभिनयार्थं लिप्यन्तरण सिनेमा टू ग्राफर कम एडिटर इत्यस्य कृते आवेदनं कर्तुं शक्यन्ते। भोः श्रोतारः, अधुना कार्यक्रमस्य अग्रे बालवल्लरी प्रभागे बालानां ज्ञानवर्धनाय जतिनः प्रस्तौति दीपोत्सव सम्बद्ध विवरणम्। अयि भो बालाः,
सर्वे प्रमुदिताः खलु? भवन्तः स्मरन्ति किम् यत् अस्माकं दीपावली पर्व सन्निकटे वर्तते? तर्हि अद्य वयं दीपावली विषये किञ्चित् विशेषम् अवगच्छामः। दीपावली भारतवर्षस्य कश्चन महान् उत्सवः अस्ति। दीपावली इत्युक्ते दीपानां समूहः। अयम् उत्सवः कार्तिकमासस्य अमावास्यायां तिथौ भवति। सायंकाले सर्वे जनाः दीपानां मालाः प्रज्वालयन्ति। दीपानां प्रकाशः अन्धकारम् अपनयति। एतत् पर्वावसरे गृहे, देवालये, आश्रमे, मठे, नदीतीरे, समुद्रतीरे एवं सर्वत्रापि दीपान् प्रज्वालयन्ति। प्रतिगृहं पुरतः आकाशदीपः प्रज्वाल्यते। दीपानां प्रकाशेन सह स्फोटकानामपि प्रकाशः भवति। पुरुषाः, स्त्रियः, बालकाः, बालिकाः च नूतनानि वस्त्राणि धारयन्ति। आपणानां च शोभां द्रष्टुं गच्छन्ति। रात्रौ सर्वे जनाः लक्ष्मीं पूजयन्ति। मिष्टान्नानि च भक्षयन्ति। सर्वे जनाः स्वगृहाणि स्वच्छानि कुर्वन्ति। सुधया लिम्पन्ति। सुन्दरैः च चित्रैः भूषयन्ति। ते स्वमित्रेभ्यः, बन्धुभ्यः च मिष्टान्नानि अपि प्रेषयन्ति। अस्मिन् दिवसे सर्वेषु विद्यालयेषु, कार्यालयेषु च अवकाशः भवति। बालकाः, बालिकाः च क्रीडनकानां, मिष्टान्नानां, स्फोटकपदार्थानां च क्रयणं कुर्वन्ति। एवं सर्वरीत्या एतत् पर्व दीपमयं भवति। अस्य पर्वणः दीपालिका, दीपोत्सवः, सुखरात्रिः, सुखसुप्तिका, यक्षरात्रिः, कौमुदी महोत्सवः इत्यादीनि नामानि अपि सन्ति। श्रोतृवृन्दाः, अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतमिति। यस्मिन् प्रभागे अस्माकं सहयोगिना सुरेशचन्द्रशर्मणा प्रस्तूयते संस्कृत, हिन्दी, मारवाड़ी भाषासु नानाविध वाक्यानि। प्रथमं वाक्यम् अस्ति भवान कः अस्ति। हिंदी भाषायां आप कौन हैं। मारवाड़ी भाषा में थे कौन छो। द्वितीयं वाक्यम् अस्ति भवतः नाम किम। हिंदी भाषा में आपका नाम क्या है। मारवाड़ी भाषा में था को नाम काई छे। तृतीयं वाक्यम् अस्ति भवतः पितुः नाम किम। हिंदी भाषा में आपके पिताजी का नाम क्या है। मारवाड़ी भाषा में था को बापू को नाम काई छे। चतुर्थम वाक्यम अस्ति भवतः मातुः नाम किम। हिंदी भाषा में आपकी माताजी का नाम क्या है। मारवाड़ी भाषा में था कि माताजी को नाम काई छे। पंचमम वाक्यम अस्ति भवान कुत्र निवसति। हिंदी भाषा में आप कहाँ रहते हो। मारवाड़ी भाषा में थे कठे रेवो छो। धन्यवादाः। अस्तु तर्हि आगता अस्ति गमनवेला अधुना, किन्तु आगामि सप्ताहे पुनर्मिलिष्यामः। तावत्पर्यन्तं भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपुष्टि प्रक्रियाम् अस्मभ्यं प्रेषयितुं शक्नुवन्ति। अस्माकं ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। सम्प्रति अनुज्ञापयन्तु अङ्कसमापनाय। मङ्गलमस्तु। नमो नमः।